भाई यह वीडियो कोई मजाक नहीं है। आज जो आप सुनने जा रहे हैं वह वाकई में अकाउंट में पैसा बरसाने वाला मंत्र है। सिर्फ 11 सेकेंड यह सिर्फ मंत्र सुन लो और फिर अकाउंट चेक करो। कुछ ऐसा दिखेगा जिसे देखकर हैरान हो जाओगे, क्योंकि आज जो मैं सुनाने जा रहा हूँ वह सिर्फ आवाज़ नहीं है, वह सिर्फ महालक्ष्मी वह भगवान शिव की कृपा से एक ऐसा दिव्य चमत्कारिक मंत्र है जिसे मैं हर रोज़ जपता हूँ और सुनता हूँ। अब बारी आपकी है तो तैयार हो जाइए, आंख बंद कर लीजिए, क्योंकि अब जो सुनने जा रहे हो वह कोई अमीर नहीं, वह भाग्यशाली लोग कहलाएंगे। वीडियो को बीच में मत छोड़ना, क्योंकि आखिर की सेकंड तक रुका वही पूरा आशीर्वाद पाएगा। और हाँ, कमेंट में ज़रूर हर हर महादेव या महालक्ष्मी अवश्य लिखें। साथ ही वीडियो को एक छोटा सा लाइक जरूर करें और चैनल को सब्सक्राइब करना ना भूलें। तो देर किस बात की, चलो सुनते हैं उस दिव्य चमत्कारिक शिव महालक्ष्मी मंत्र को। मंत्र इस प्रकार हैं। ओम ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। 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 ओम ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं
क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्म्यै नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मे नमः।
ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मै नमः। ॐ ह्रीं श्रीं क्लीं नमः शिवलक्ष्मै नमः। ॐ ह्रीं श्रीं